अथ 63 सर्गः। स राजपुत्रः प्रियया विहीनः शोकेन मोहेन च पीड्यमानः विषादयन् भ्रातरमार्तरूपो भूयो विषादम् प्रविवेश तीव्रम्। स लक्ष्मणम् शोकवशाभिपन्नम् शोके निमग्नो विपुलेतु रामः उवाच वाक्यम् व्यसनानुरूपमुष्णम् विनिश्वस्य रुदन् स शोकम्। न मद्विधो दुष्कृतकर्मकारी मन्ये द्वितीयोऽस्ति वसुन्धराया शोकानुशोको हि परम्पराया मामेति भिन्दन् हृदयम् मनश्च। पूर्वम् मया नूनमभीप्सितानि पापानि कर्माण्यसकृत्कृतानि तत्रायमद्यापतितो विपाको दुःखेन दुःखम् यदहम् विशामि। राज्यप्रणाशः स्वजनैर्वियोगः पितुर्विनाशो जननी वियोगः सर्वाणि मे लक्ष्मणशोकवेगमापूरयन्ति प्रविचिन्तितानि। सर्वम् तु दुःखम् मम लक्ष्मणेदम् शान्तम् शरीरे वनमेत्यक्लेशम्। सीतावियोगात् पुनरप्युदीर्णम् काष्ठैरिवाग्निः सहसोपदीप्तः सा नूनमार्या मम राक्षसेन ह्यभ्याहृता कंसमुपेत्य भीरुः। अपस्वरम् सुस्वर विप्रलापा भयेन विक्रन्दितमत्यभीक्ष्णम्। तौ लोहितस्य प्रियदर्शनस्य सदोचितावुत्तमचन्दनस्य वृत्तौ स्तनौ शोणितपङ्कदिग्धौ नूनम् प्रियाया मम नाभिपातः। तच्छ्लक्ष्णसुव्यक्तमृदुप्रलापम् तस्या मुखम् कुञ्चितकेशभारम् रक्षोवशम् नूनमुपागताया न भ्राजते राहुमुखे यथेन्दुः। ताम् हारपाशस्य सदोचिताम् ताम् ग्रीवाम् प्रियाया मम सुव्रताया रक्षांसि नूनम् परिपीतवन्ति शून्ये हि भित्त्वा रुधिराशनानि। मया विहीना विजने वने सा रक्षोभिराहृत्य विकृष्यमाणा नूनम् विनादम् कुररीव दीना सा मुक्तवत्यायतकान्तनेत्रा। अस्मिन्मया सार्धमुदारशीला शिलातले पूर्वमुपोपविष्टा कान्तस्मिता लक्ष्मणजातः सा त्वामाह सीता बहुवाक्यजातम्। गोदावरीयम् सरिताम् वरिष्ठा प्रिया प्रियाया मम नित्यकालम्। अप्यत्र गच्छेदिति चिन्तयामि नैकाकिनी याति हि सा कदाचित्। पद्मानना पद्मपलाशनेत्रा पद्मानि वानेतुमभिप्रयाता तदप्ययुक्तम् न हि सा कदाचिन्मया विना गच्छति पङ्कजानि। कामम् त्विदम् पुष्पितवृक्षषण्डम् नानाविधैः पक्षिगणैरुपेतम् वनम् प्रयातानु तदप्ययुक्तमेकाकिनी साति बिभेति भीरुः। आदित्यभो लोककृता कृतज्ञलोकस्य सत्यानृतकर्म साक्षिन् मम प्रिया सा क्व गता हृता वाशंसस्व मे शोकहतस्य सर्वम्। लोकेषु सर्वेषु न नास्ति किञ्चिद्यत्तेन नित्यम् विदितम् भवेत्तत्। शंसस्व वायो कुलपालिनीम् ताम् मृता हृता वा पथि वर्तते वा इतीव तम् शोकविधेयदेहम् रामम् विसञ्ज्ञम् विलपम् तमेव। उवाच सौमित्रिरदीनसत्त्वोऽन्याय्ये स्थितः कालयुतम् च वाक्यम्। शोकम् विसृज्याद्य धृतिम् भजस्व सोत्साहता चास्तु विमार्गणे स्याः। उत्साहवन्तो हि नरा न लोके सीदन्ति कर्मस्वति दुष्करेषु। इतीव सौमित्रिमुदग्रपौरुषम् ब्रुवन्तमार्तो रघुवंशवर्धनः। न चिन्तयामास धृतिम् विमुक्तवान् पुनश्च दुःखम् महदभ्युपागमत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 63 सर्गः।